श्री सूर्यमंडलस्तोत्र। नमः सवित्रे जगदेकचक्षुषे जगत प्रसूति स्थितिनाश हेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरंचि नारायण शंकरात्मने। नमोस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वित संभवात्मने सहस्रयोगोद्भव भाव भागिने सहस्र संख्यायुगधारिणे नमः। यनमण्डलं दीप्तिकरं विशालं रतनप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमय दिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत् सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं व्याधिविनाशदक्षं यद्यज्ञजुहुषामसु सम्प्रगीतं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यद्योगिनो योगजुषां च सङ्घाः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिहमर्त्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पाक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं विश्वसृजं प्रसिद्धमुत्पत्तिरक्षा प्रलयप्रगलभं यस्मिन् जगत् संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं सर्वगतस्य विष्णुरात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यनमण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। श्री सूर्यहृदयस्तोत्र। व्यास उवाच अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋग्यजुः सामसंभवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः। ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे। नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे। त्वमेव ब्रह्म परम मापो ज्योतिरसोऽमृतं भूर्भुवः स्वस्तमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामीकपर्दिनं। त्वमेव विश्वं बहुधा जातयज्जायते च यत्
नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमाय ते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अंबिकापतये तुभ्यं उमायाः पतये नमः नमोस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यम् आदित्याय नमोस्तु ते नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां नमस्यामि परम ज्योतिर् ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारी शरीरिणां नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि यत्तद्वै सूर्ये हृदयं जप्त्वास्तवमनुत्तमं प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्ये हृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं ऋषिसङ्घैर्निषेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य वह्निं विधिवत् जुहुयाज्जातवेदसं ऋक्वितपुत्रेथ वत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लांबरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः श्री सूर्य कवच स्तोत्रम् याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरये शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कंठं वे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्ष्यः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वांगं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यग् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति नमः सवित्रे जगदेकचक्षुषे जगतप्रसूति स्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शङ्करात्मने नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्यायुगधारिणे नमः यनमण्डलं दीप्तिकरं विशालं रतनप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं
समस्ततेजोमय दिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत् सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं व्याधिविनाशदक्षं यद्रज्ञजुहुसामसु सम्प्रगीतं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यद्योगिनो योगजुषां च सङ्घाः पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिहमर्त्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पाक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं विश्वसृजं प्रसिद्धमुत्पत्तिरक्षा प्रलयप्रगलभं यस्मिन् जगत्संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं सर्वगतस्य विष्णु आत्मा परम धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यनमण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। श्री सूर्यहृदयस्तोत्रम्। व्यास उवाच अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋग्यजुः सामसंभवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परम मापो ज्योतिरसोऽमृतं भूर्भुवः स्वस्तमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामीकपर्दिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अंबिकापतये तुभ्यं उमायाः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यम् आदित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां नमस्यामि परम ज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारी शरीरिणां नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय
त्वां प्रपद्ये सदैव हि यत्तद्वै सूर्ये हृदयं जप्त्वास्तवमनुत्तमं प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्ये हृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं ऋषिसङ्घैर्निषेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य वह्निं विधिवत् जुहुयाज्जातवेदसं ऋक्वितपुत्रेथ वत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। श्रीसूर्यकवचस्तोत्रम् याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरये। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कंठं वे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्ष्यः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वांगं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यग् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। नमः सवित्रे जगदेकचक्षुषे जगतः प्रसूति स्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शङ्करात्मने नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्यायुगधारिणे नमः। यनमण्डलं दीप्तिकरं विशालं रतनप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमय दिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत् सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं व्याधिविनाशदक्षं यद्रज्ञजुहुसामसु सम्प्रगीतं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यद्योगिनो योगजुषां च सङ्घाः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिहमर्त्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पाक्षयकारणं च
पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विश्वसृजं प्रसिद्धमुत्पत्तिरक्षा प्रलयप्रगलभम् यस्मिन् जगत् संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वगतस्य विष्णुरात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्गाः यन्मण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। श्री सूर्यहृदयस्तोत्र। व्यास उवाच अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैर्यजुः सामसंभवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परम मापो ज्योतिरसोऽमृतम् भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामीकपर्दिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अंबिकापतये तुभ्यं उमायाः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यम् आदित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां नमस्यामि परम ज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारी शरीरिणां नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि यत्तद्वै सूर्ये हृदयं जप्त्वास्तवमनुत्तमं प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्ये हृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं ऋषिसङ्घैर्निषेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य वह्निं विधिवत् जुहुयाज्जातवेदसं ऋक्वितपुत्रेथ वत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। श्रीसूर्यकवचस्तोत्रम्। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं
शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरये। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कंठं वे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्ष्यः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वांगं सकलेश्वरः सूर्यरक्ष्यात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यग् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। नमः सवित्रे जगदेकचक्षुषे जगतप्रसूति स्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शङ्करात्मने नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्यायुगधारिणे नमः। यनमण्डलं दीप्तिकरं विशालं रतनप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमय दिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत् सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं व्याधिविनाशदक्षं यद्रज्ञजुहुसामसु सम्प्रगीतं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यद्योगिनो योगजुषां च सङ्घाः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिहमर्त्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पाक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं विश्वसृजं प्रसिद्धमुत्पत्तिरक्षा प्रलयप्रगलभं यस्मिन् जगत् संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं सर्वगतस्य विष्णु आत्मा परम धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यनमण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। श्रीसूर्यहृदयस्तोत्रम्। व्यास उवाच
अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋग्यजुः सामसंभवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परम मापो ज्योतिरसोऽमृतं भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामीकपर्दिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अंबिकापतये तुभ्यं उमायाः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यम् आदित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां नमस्यामि परम ज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारी शरीरिणां नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि यत्तद्वै सूर्ये हृदयं जप्त्वास्तवमनुत्तमं प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्ये हृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं ऋषिसङ्घैर्निषेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य वह्निं विधिवत् जुहुयाज्जातवेदसं ऋक्वितपुत्रेऽथ वत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः श्रीसूर्यकवचस्तोत्रम् याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरये शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कंठं वे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्ष्यः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वांगं सकलेश्वरः सूर्यरक्ष्यात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यग् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। नमः सवित्रे जगदेकचक्षुषे जगत प्रसूति स्थितिनाश हेतवे
त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शङ्करात्मने नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्यायुगधारिणे नमः यनमण्डलं दीप्तिकरं विशालं रतनप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमय दिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत् सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं व्याधिविनाशदक्षं यद्रज्ञजुहुसामसु सम्प्रगीतं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यद्योगिनो योगजुषां च सङ्घाः पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिहमर्त्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पाक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं विश्वसृजं प्रसिद्धमुत्पत्तिरक्षा प्रलयप्रगलभं यस्मिन् जगत् संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं सर्वगतस्य विष्णु आत्मा परम धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यनमण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। श्रीसूर्यहृदयस्तोत्रम्। व्यास उवाच अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋग्यजुः सामसम्भवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परम मापो ज्योतिरसोऽमृतं भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामीकपर्दिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमायते नमो नमस्ते रुद्राय
त्वामहं शरणं गतः। हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः। अंबिकापतये तुभ्यं उमायाः पतये नमः। नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने। विलोहिताय भर्गाय सहस्राक्षाय ते नमः। नमो हंसाय ते नित्यम् आदित्याय नमोऽस्तु ते। नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः। प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरम्। हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां। नमस्यामि परम ज्योतिर्ब्रह्माणं त्वां परां गतिं। विश्वं पशुपतिं भीमं नरनारी शरीरिणां। नमः सूर्याय रुद्राय भास्वते परमेष्ठिने। उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि। यत्तद्वै सूर्ये हृदयं जप्त्वास्तवमनुत्तमम्। प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम्। इदं पुत्राय शिष्याय धार्मिकाय द्विजातये। प्रदेयं सूर्ये हृदयं ब्रह्मणा तु प्रदर्शितम्। सर्वपापप्रशमनं वेदसारसमुद्भवम्। ब्राह्मणानां हितं पुण्यं ऋषिसङ्घैर्निषेवितम्। अथागम्य गृहं विप्रः समाचम्य यथाविधि। प्रज्वाल्य वह्निं विधिवत् जुहुयाज्जातवेदसम्। ऋक्वितपुत्रेथ वत्नी वा शिष्यो वापि सहोदरः। प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि। पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः। अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। श्रीसूर्यकवचस्तोत्रम्। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल। सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं। देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं। ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरये। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः। नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कंठं वे सुरवन्दितः। स्कन्धौ प्रभाकरः पातु वक्ष्यः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वांगं सकलेश्वरः। सूर्यरक्ष्यात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके। दधाति यः करे तस्य वशगः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यग् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। नमः सवित्रे जगदेकचक्षुषे जगतः प्रसूति स्थितिनाशहेतवे। त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शङ्करात्मने। नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने। सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्यायुगधारिणे नमः। यनमण्डलं दीप्तिकरं विशालं रतनप्रभं तीव्रमनादिरूपं। दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं भावनमुक्तिकोविदं। तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं। समस्ततेजोमय दिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां।
यत् सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं व्याधिविनाशदक्षं यद्रग्यजुहुसामसु सम्प्रगीतं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यद्योगिनो योगजुषां च सङ्घाः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिहमर्त्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पाक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विश्वसृजं प्रसिद्धमुत्पत्तिरक्षा प्रलयप्रगलभं यस्मिन् जगत्संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वगतस्य विष्णुरात्मा परमधाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यन्मण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। श्री सूर्यहृदयस्तोत्र। व्यास उवाच अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋग्यजुः सामसंभवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परम मापो ज्योतिरसोऽमृतं भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामीकपर्दिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अंबिकापतये तुभ्यं उमायाः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यम् आदित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां नमस्यामि परम ज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारी शरीरिणां नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि यत्तद्वै सूर्ये हृदयं जप्त्वास्तवमनुत्तमं प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरं
इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदय ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं ऋषिसङ्घैर्निषेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य वह्निं विधिवत् जुहुयाज्जातवेदसं ऋक्वितपुत्रेथ वत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। श्री सूर्य कवच स्तोत्रम्। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरये। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कंठं वे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्ष्यः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वांगम सकलेश्वरः सूर्यरक्ष्यात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यग् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति।